ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नम् पद्मासीनं समन्तात् स्तुतममगणैर्व्याघ्रकृत्यं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुप्जगत्यानुष्टुप्पङ्क्त्या सह बृहत्युष्णीहा ककुप्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्चतुःपदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृताः सह प्रमार्खयाः सप्तदैव्याः पूर्वे खां पन्था मनुदृश्य धीरा अन्वलेभिरेरथ्यो न रश्मीन्न जज्जाग्रतो दूरमुदैतिदैवन्तदुसुप्तस्य तथैवैति दूरङ्गमञ्ज्योतिकान् ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपशो मनीखिनो जन्ये कृण्वन्ति विदधे कुधीराः जदपूर्वं जक्षमन्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरामृतं प्रजासु यस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन जन्यस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुखि यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिंश्चित्तगु सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्वानिव जन्मनुख्यान्नेनीयते भीषोभर्वाजिन इव रत्प्रतिष्ठं जदजिरन् जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु। अथ द्वितीयोऽध्यायः। हरिः ओम्। सहस्रशीरेखा पुरुखाः सहस्राक्षाः सहस्रपात स भूमिगुं सर्वतस्पृत्वा त्यतिष्ठद्दशाङ्गुलं पुरुख एवेदग्गुं
सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वस्येशानो यदन्येनातिरोहति एतावानस्य महिमा तोज्यायाश्च भूरुखाः पादोऽस्य विश्वाभूत नित्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयित्पुरुखाः पादोऽस्येह भवत्पुनः ततो विख्वं वक्रामत्स शनानशने अभि ततो विराडज यतविराजो अधिपुरुखाः स जातो अत्यर्च्यत पश्चाद्भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूताः सम्भृतं प्रेखदाज्यम् पशुस्तांश्चक्रे वायव्य नारण्याग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरेचाः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजस्तस्मादजायत तस्मादश्वा अजायन्त जेके चोभयादताः गावो जज्ञिरे तस्माज्जात अजावयाः तञ्जज्ञं वरैः प्रोक्षन् पुरुखं जातमग्रताः तेन देवा अयजन्त साध्या रेखयश्च जे यत्पुरुखं यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपाद उच्येते ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्याः कृताः ऊरुतदस्य यद्वैश्याः पद्भ्यागुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखदग्निरजायत नाभ्या आसीदन्तरिक्षगु शीर्ष्णोद्यौः समवर्तत पद्भ्यां भूमिर्दिशाः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुखेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासि दाज्यं ग्रीक्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्त समिधाः कृताः देवा यद्यज्ञन्तन्वान् अबध्नन् पुरुखं पशुं जन्येन जन्यमयजन्त देवस्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमा नाः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन् तमसः परस्तात्
तमेव वेदित्वा ति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा द्विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवन निविश्वा जो देवेभ्य आतपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तु देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देव असन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इष्णन्निखाणामुम्म इखाण सर्वलोकम् इखाण। अथ तृतीयोऽध्यायः। हरिः ओम्। आशुः शीशानो बृहभो न भीमो घनाघनः क्षोभणश्च रेखणीनाम् सङ्क्रन्दनो निमिष एकवीराः शतघ्नोषेण अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिके न जिष्णुना जुत्कारे न दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वन् जुधो नर इखुहस्ते न तृष्णा स इखुहस्तैः सनिखं गिभिर्वशी सग्गुस्रष्टा स युध इन्द्रो गणेन सग्गुस्रष्टजित्सो मपाबाहुषध्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथे न रक्षोहामित्राम् अपवाधमानः प्रभञ्जन्सेनाः प्रमृणो जुधा जयन्नस्म कमेध्यवीता रथानाम् बलविज्ञायस्तवीराः प्रवीराः सहस्वान्वाजि सहमान उग्राः अभिवीरो अभिसत्वान् सहोजा जैत्रमिन्द्ररथमा तिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुञ्जयन् तमज्मप्रामृणन्तमोजसा इमग्गुं सजाता अनुविरायध्वमिन्द्रग्गु सखायो अनुसग्गु रभध्वम् अभिगोत्राणि सहसा गाहमानोदयोऽप्वीराः शतमन्युरिन्द्राः दुश्चवनः प्रेतनाखाडयुध्योऽस्माकग्गुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणाजन्यः पुरएतु सोमः देवसेनानामभिभञ्जतीनां जयन्ति नामरुतो जन्त्वग्रम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुताग्गु शर्ध उग्रम् महामनसां भुवनच्यवानां घोखो देवानां जयतामुदस्थात उद्धरेखयमघवन्न युधान्यत्सत्त्वानां मकानां मनाग्मुषि
उद्वृत्रहन्वा जीनान्यद्रथानाञ्जयतान् जन्तुघोखाः अस्माकमिन्द्राः समृते खुद्वजे खुस्माकञ्ज इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मात् देव अवताहवेखु अमीकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निर्दहरत्सुशोकैरन्धेनामित्रस्तमसा सचन्ताम् अवसृष्टा परापतशरव्ये ब्रह्मसगुंषिते गच्छामित्रान् प्रपद्यस्व मीखां कञ्चनोच्छिखः प्रेता जयत नर इन्द्रो वः शर्म यच्छतु उग्रावाः सन्तु बाहवो न धृख्या यथा सथ असौजासेनामरुतः परेखामभ्यैति न ओजसा स्पर्धमाना ताङ्गूहततमसा पव्रते न जधामि अन्यो अन्यन् न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि ते ब्रह्मणाच्छ दयामि सोमस्त्वा राजा मृतेनानुवस्तां पुरोर्परीयो वरुणस्ते कृणोतु जयन्तन्त्वा नु देवा मदन्तु। पथ चतुर्थोऽध्यायः। हरिः ओम्। बिभ्राट् बृहत्पिबतु सौम्यं मध्वा युर्ददग्यपतावविहृतं वातजूतोजो अभिरक्षतत्मना प्रजाः पुपोख पुरोधा विराजति उदुत्यञ्जातवेदसन् देवं वहन्ति केतवः दृशे विश्व यसूर्जं जेनापावकचक्षसा हुरण्यन्तञ्जनां अनु त्वं वरुण पश्यसि दैव्यावद्वर्जु आगतग्गु रथेन सूर्यत्वचा मध्वाजन्यग्गु समञ्जाथे तं प्रत्नाथायं वेनश्चित्रन्दे वानं तं प्रत्नाथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बरेहि खतग्गुस्वर्विदं प्रतीचीनं वृजनं दोहसेदुनिम शुञ्जयन्तमनुय सुवर्धसे अयं वेनश्चोदयत्प्रश्निगर्भ ज्योतिर्जरायु रजसो विमाने इममपाग्मुसङ्गमे सूर्यस्य शिशन्नभ्यप्रा मतिभिरिहन्ति चित्रं देवाना मुदगादनीकञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यावा पृथिवी अन्तरिक्षज्ञो सूर्य आत्मा जगतस्तस्थुखश्च आन ईडाभिर्विदथे सुषष्टि विश्वानराः सविता देवहेतु अपि यथा जुवानो
मत्सथानो विश्वन् जगदभिपित्वे मनीखा जदद्य गच्छ व्रत्रहन्नुदगा अभिसूर्ज सर्वन्तदिन्द्र ते वशे तरणे विश्वदरेशतोज्यो तिक्रेदसि सूर्ज विश्वमाभा शिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मध्याकर्तोर्विततज्ञो संजभार जदेदयुक्तहरिताः सधस्थादाद्रात्रिब्बा सस्तनुते सीमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुतेद्यो रूपस्थे अनन्तमन्यदृषदस्य पाजाः कृष्णमन्यद्धरिताः सम्भरन्ति वन्महासि सूर्यबडा दित्यमहासि महस्ते सतो महिमा पनस्यते धा देवमहासि वट्सूर्यश्रवसा महासि सत्र देवमहासि मह्नादेवानामासुर्जाः पुरोहितो विभुज्योतिरदाख्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमा न ओजसा प्रतिभागन् न दीधिम अद्या देवा उदिता सूर्यस्य निरग्मुहसः पिप्रेता निरवद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन् अथ पञ्चमोऽध्यायः हरिः ओम् नमस्ते रुद्रमन्यवऊतो तैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशीः जामिखुङ्गिरिशन्तहस्ते बिभर्ख्यस्तवे शिवाङ्गिर्त्रताङ्कुरुमा हिग्गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरीश छावदामसि यथा नः सर्पमिज्जगद यक्ष्मग्गुंसुमना असत अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिखक अहिंश्च सर्वाञ्जं भयन् सर्पाश्च जातु धान्यो धराचीः परासुव असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलाः जे चैनग्नो रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखाग्गुहेड ईमहे असौजो सर्पति नीलग्रीवो विलोहिताः उतैनङ्गोपा अदृश्यन् न दृश्यन्नुदाहार्जाः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवा यसहस्राक्षाय मीढुके
अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जम् जाश्च ते हस्त इखवः पराता भगवो पप विजयन्धनुः कपर्दिनो विशल्यो बाणवात अनिशन्नस्य जा इखव घोरस्य निकङ्गधिः जातेः तिर्मे दुष्ट बहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वताः अथो ज इखुधस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्ट्वग्गो सहस्राक्षसते खुधे निशीर्जशल्यानां मुख शिवो नः सुमना भव नमस्त आयुधायान तताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानोऽवधेः पितरं मोतमातरं मानः प्रियास्तन्वोरुद्ररीरिखः मानस्तु केतनये मान आयुखि मानो गोकुमानो अश्वे खुरीरिखः मानो वीरान्नुद्रभा मीनोऽवधीरेह विक्मन्तः सदमित्वा हवामहे नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्विञ्जरा यत्विखीमते पथीनां पतये नमो नमो हरिकेशाय पवेतिने पुष्टानां पतये नमो नमो बब्लुषा यव्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमः सूताया हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय खदीनां पतये नमो नमो मन्त्रिणे वाणिज्यं यक्षाणां पतये नमो नम उच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नाय तया धावते सत्त्वानां पतये नमो नमः सहमान यनिव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभा यस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो
वञ्चते परिवञ्चते स्तं यूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रेकायभ्यो जिघाग्ंसद्भ्यो मुष्णातां पतये नमो नमो सेमद्भ्यो नक्तञ्चरद्भ्यो विक्रन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलञ्चानां पतये नमो नम इखुमद्भ्यो धन्व इभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम यच्छद्भ्यो स्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो श्वपतिभ्यश्च वो नमो नम आभ्यधिनेभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्त्रगो हतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रियेभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वानेभ्यो मृगयुभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्पाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय च शिपिविष्टाय च नमो मेधुष्टमाय चेखुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरेखीयसे च नमो वृद्धाय च सवृद्धे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजीराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो न देयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय
य च नम उर्वर्जाय च खल्य य च नमोऽपन्य य च कक्ष्याय च नमः श्रवाय च प्रतिश्रव य च नम आशुकेनाय च शूरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो पर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्य य च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेकुदिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेय य च वैशन्ताय च नमः कूप्याय च वट्याय च नमो विध्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च ऋणाय च नमः शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रीवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्जाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शक्व्याय च फेन्याय च नमः सीगत्याय च प्रवाज्याय च नमः किग्गुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नम हिरण्याय च प्रवत्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेष्जाय च नमो हृदज्जाय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पाग्गुंसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गूरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुकृद्भ्यो शवो नमो नमो वाहाकिरिकेभ्यो देवानाग्निहृदयेभ्यो नमो द्विचिन्वत्केभ्यो नमो विक्षीणत्केभ्यो नम आनिरेहतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेकां पशूनां भेर्मारोमोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीरा यप्रभरामहे मतिः
यथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननतुरं जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवारुदस्य भेखजी तयानो मृडजीवसे परिनो रुद्रस्य हे त्रिवृणक्तु परित्वेखस्य धर्मतिरघा युः अवस्थिरामघवद्भ्यस्तनुक्वमीढ्वस्तु कायतनयाय मृड मेधुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निध यकृत्यं वसान चरपिनाकं बिभ्रदागहि विकीर्द्रविलो हितनमस्ते अस्तु भगवः जास्ते सहस्रज्ञो हेतयोऽन्यमस्मन्निवपन् तुताः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशानो भगवः पराचीनमुखाकृति असंख्याता सहस्राणि जे रुद्र अधिभूम्यां ते खगुंसहस्रयो जने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेन्तरिक्षे भवा अधि ते खगुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवग्गो रुद्रा उपश्रिताः ते खगुंसहस्रयो जने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः ते खगुंसहस्रयो जने वधन्वानि तन्मसि जे वृक्षे कुशकपिञ्जर नीलग्रीवा विलोहिताः ते खगुंसहस्रयो जने वधन्वानि तन्मसि जे भूतानामधिपतयो देशिखासः कपर्दिनः ते खगुंसहस्रयो जने वधन्वानि तन्मसि जे पथां पथिरक्षय ऐलव्रेदा आयुर्जुधः ते खगुंसहस्रयो जने वधन्वानि तन्मसि जे तीर्थानि प्रचरन्ति श्रेकाहस्ता निखङ्गिणः ते खगुंसहस्रयो जने वधन्वानि तन्मसि जेन्ने खुब्विविध्यन्ति पात्रे कुपिबतो जनान्न ते खगुंसहस्रयो जने वधन्वानि तन्मसि ज एतावन्तश्च भूयागुंसश्च दिशो रुद्र वीतस्थिरे ते खगुंसहस्रयो जने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जे दिविजे कां वरेखमिखवाः तेभ्यो 10 प्राचीर्दश दक्षिणा 10 प्रतीचीर्दशो दीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेजन् दिग्मोजश्च नो द्वेष्टिता मे
काञ्जं भेदध्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेघां वात इखवाः तेभ्यो 10 प्राचीर्दश दक्षिण 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते द्विग्मोजश्च नो द्वेष्टितमे खाञ्जं भेदध्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खामन्नमिखवाः तेभ्यो 10 प्राचीर्दश दक्षिण 10 प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते द्विग्मोजश्च नो द्वेष्टितमे खाञ्जं भेदध्मः अथ षष्ठोऽध्यायः हरिः ओम् वयगुंसोमव्रते तव मनस्तनु खुबिभ्रताः प्रजावन्तः सचेमहि एखते रुद्रभागाः सहस्वस्राम्बिकया तञ्जोखस्व स्वाहैखते रुद्रभाग आकुस्ते पशुः अवरुद्रमदीमश्चवदेवन्त्र्यम्बकम् यथा नोपस्य संस्कारद्यथानः श्रेयसंस्कारद्यथानो व्यवसाययात भेखजमसि भेखजङ्गवेश्व यपुरुखाय भेखजम् सुखं मेखाय मेख्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयममृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धन दितो मुक्षीयमामुतः एतत्ते रुद्रावसन्ते न परो मुजवतोतिः अवततधन्वा पिनाकावसः कृत्तिवास अहिगुंसन्नः शिवोतिः त्र्यायुखञ्जमदग्नेः कश्यपस्य त्र्यायुखम् यद्देवे कुत्रायुखं तन्नो अस्तु त्र्यायुखम् शिवो नाम स्वधितिस्ते पिता नमस्ते अस्तु माम हिगुंसीः निवर्तयाम्यायुखेन्नाद्य यप्रजननाय रायस्पु खाय सुप्रजास्व यसुवीर्जाय अथ सप्तमोऽध्यायः हरिः ओम् उग्रश्च भीमश्च ध्वान्तश्च धूनिश्च सासवांश्चाभियुग्वा च विक्षिपः स्वाहा अग्निगुं हृदयेनाशनिगुं हृदयाग्रेण पशुपतिं कृत्स्नहृदयेन भवञ्जक्ना शर्वं तस्नाप्यामीशानं मन्युनामः देवमन्तः परेशव्येनोग्रं देवं वनिष्ठुनावसिष्ठः नुः शृङ्गीनिकोश्याभ्याम्
उग्रं लोहितेन मित्रज्ञो सौवृत्येन रुद्रं दौर्वृत्येनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदात् भवस्य कण्ठज्ञो रुद्रस्यान्ताः पार्श्व्यं महादेवस्य चक्रेच्छर्पस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा स्थभ्यः स्वाहा स्थभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा सञ्जासाय स्वाहा व्यासाय स्वाहो व्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा घर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहात्याव पृथिवीभ्यः स्वाहा अथाष्टमोऽध्यायः हरिः ओम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जन्येन कल्पन्तं प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च आधितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जन्येन कल्पन्तं ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे ङानि च मे स्थेनि च मे परुगुकी च मे शरीराणि च म आयुश्च मे जरा च मे जन्येन कल्पन्तं ज्येष्ठ्यं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे म्भश्च मे जीमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरेहिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जन्येन कल्पन्तं सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे मोहश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमानं च मे सूक्तं च मे सुकृतं च मे जन्येन कल्पन्तं ऋतं च मे मृतं च मे यक्ष्मं च मे नाम यच्च मे जीवातुश्च मे
दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जन्येन कल्पन्तं जन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सुश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जन्येन कल्पन्तं शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जन्येन कल्पन्तं ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृखिश्च मे दृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे जन्येन कल्पन्तं रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे अन्नं च मे क्षुच्च मे जन्येन कल्पन्तं वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुगं च मे सुपथ्यं च मरुद्धं च म ऋद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मातिश्च मे सुमतिश्च मे जन्येन कल्पन्तं व्रीडयश्च मे जवाश्च मे माखाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमश्च मे मसूराश्च मे जन्येन कल्पन्तं पश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रपु च मे जन्येन कल्पन्तं अग्निश्च म आपश्च मे विरुधश्च म उखधयश्च मे कृष्टपच्याश्च मे कृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे जन्येन कल्पन्तं वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे नश्च म इत्या च मे गतिश्च मे जन्येन कल्पन्तं अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जन्येन कल्पन्तं मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जन्येन कल्पन्तं पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे
जन्येन कल्पन्तं अग्गुंश्च मे रश्मिश्च मे दाब्जश्च मे धीपतिश्च म उपागुंश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे रातिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जन्येन कल्पन्तं आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निखकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हार्यो जानश्च मे जन्येन कल्पन्तं सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिखवणे च मे पूतभृच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे ववृथश्च मे स्वगाकारश्च मे जन्येन कल्पन्तं अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दीतिश्च मे दीतिश्च मे द्यौश्च मे गुलयः शक्वरयो दिशश्च मे जन्येन कल्पन्तं व्रतञ्च म ऋतवश्च मे तपश्च मे संवत्सरश्च मे होरात्रि ऊर्ध्वष्ठिवे बृहद्रथन्तरे च मे जन्येन कल्पन्तं एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जन्येन कल्पन्तं चतस्रश्च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे खत्रिंशच्च मे खत्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जन्येन कल्पन्तं त्रयविश्च मे त्रयवी च मे द्वितीयवाच्च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तृजवाच्च मे तृजौहि च मे जन्येन कल्पन्तं पष्ठवाच्च मे पष्ठौहि च म उक्षा च मे वशा च म रेखवश्च मे वेहच्च मे नड्वांश्च मे धेनुश्च मे जन्येन कल्पन्तं
वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा मुग्धाय स्वाहा मुग्धाय वैनग्मो क्षीणाय स्वाहा विनग्मो क्षीणान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेरान्मित्राय जन्ता सिजमन ऊर्जे त्वा पृष्ट्यैत्वा प्रजा नान्त्वाधिपत्याय आयुर्जन्येन कल्पतां प्राणो जन्येन कल्पतां चक्षुर्जन्येन कल्पताग्श्रोत्रं जन्येन कल्पतां वाग्यज्ञेन कल्पता मनोजन्येन कल्पतामात्मा जन्येन कल्पतां ब्रह्माजन्येन कल्पतां ज्योतिर्जन्येन कल्पताग्स्वर्जन्येन कल्पतां पृष्ठञ्जन्येन कल्पतां जन्योजन्येन कल्पतां स्तोमश्च जश्च ऋक्च साम च बृहच्च रथन्तरञ्च स्वर्देवा अगन्मामृता अभूमप्रजापतिः प्रजा अभूमव्येत् स्वाहा। अथ शान्ति अध्यायः। हरिः ओम्। ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मेच्छिद्रं चक्षुखो हृदयस्य मनसो वाति त्रण्णं बृहस्पतिं मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात्। कयानश्चित्र आभुवदूती सदा वृधाः सखा कया शचिष्ठया वृता कस्त्वा सत्यो मदानामग्गो हिष्ठो मत्सदन्धसः दृढाचिदारुजिह्वसु अभिखुणः सखीना मविता चरित्रेण शतं भवास्यूतिभिः कया त्वन्न ऊत्या विप्रमन्दसे बृहन्न कया स्तोत्रेभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुक्पदे शन्नो मित्रः शं वरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवताग्निशन्नस्तपतु सूर्यः शन्नः कनिक्रतद्देवः पर्जन्यो अभिवरेखतु अहनिशं भवन्तु नः शग्रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवता मवोभिः शन्न इन्द्र वरुणारातहव्या शन्न इन्द्रापूखणा वाजसातौ शमिन्द्र सोमासुविताय शञ्जोः शन्नो देवीरभिष्टय आपो भवन्तु पीतये शञ्जोरभिस्रवन्तु नः
स्यो न पृथिवीनो भवानृक्षरा निवेशनि यच्छानः शर्म सप्रथाः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महीरणाय चक्षसे यो वाह शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपूजन यथा जनाः द्यौः शान्तिरन्तरिक्षग्नो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि त्रेते दृग्मोहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृग्मोहमा ज्योक्ते सन्दृशिजीभ्या संज्योक्ते सन्दृशिजीभ्यासं नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यांस्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यग्गो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आप ऊखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजञ्च वयं दिक्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतज्ञो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात अथ स्वस्ति अध्यायः हरिः ओम् स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यं विष्णोरराटमसि विष्णोः स्नप्त्रेस्थो विष्णोः स्यूरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता पातु देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्य
सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामासि स्वधीतिस्ते पिता नमस्ते अस्तु माम हिग्गुंसीः निवर्तयाम्यायुकेन्नाद्य यप्रजननाय रायस्वो खाय सुप्रजास्त्व यसुवीर्जाय विश्वानि देव सवेतर्दुरिता निपरासुव जद्भद्रं तन्न आसुव द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदानाग्मुरसो यत्साम सर्वैखा मेतद्वेदानाग्मुरसेना विकिञ्चति ॐ शान्तिः शान्तिः शान्तिः।